श्रीमद् भगवद गीता अध्याय 1 अर्जुन विषाद योग। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे संवेता युयुत्सवः मामकाः पांडवाश्चैव किं कुर्वत् संजय। संजय उवाच दृष्ट्वा तु पांडवानीक व्यूढ दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनं ब्रवीत् पश्यैता पाण्डुपुत्राणामाचार्य महती चमू व्यूढ़ा द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेशवासा भीमार्जौन समायुधि युयुधानो विराश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित कुन्तिभोश्च शैब्यश्च नरपुंगवः युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रश्च महारथः द्रौपदेयाश्च सर्वशः अस्माक तु विशिष्टा ये तानि बोध द्विजोत्तम नायकामं सैन्यस्य संज्ञार्थ तान्द्रवीमिते भवान् भीष्मश्च करश्च कृपश्च समितिञ्जयः अश्वत्थामा विकरश्च सौमदत्तिस्तथैवच अनेच बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्त तदस्माक बल भीष्माभिरक्षित पर्याप्त त्विद्मेतेषा बल भीमाभिरक्षित अयनेषुच सर्वेषु यथाभागम् स्थिताः भीष्मेवाभिरक्षन्तु भवन्तः सर्व एवि तस्य संजन्यन् हर्ष कुरुवरुद्धः पितामहः सिंहनाद विन्द्योच्चैः शुख दध्मु प्रतापवान् ततः शुखाश्च भैर्यश्च पणवानक गोमुखा सहसेवाभ्यहन्यन्तस् शब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौष्खु प्रदध्मतुः पाञ्चजन्यं हृषिकेशो देवदत्तं धनञ्जयः पौण्ड्र दध्मु महाशंख भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणि पुष्पकौ काश्यश्च परमेश्वासः शिखण्डीच महारथः धृष्टद्युम्नो विराश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शुखान् दध्मुः पृथक् पृथक् घोषो धार्तराष्ट्राणा हृदयानि व्यदार्यत् नश्च पृथिवी चैव तुमुलोऽभ्यनुनाद्यन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। अर्जुन उवाच ऋषिकेश तदा वाक्यमिदमाह महीपते सेनयोरुभयोर्मध्ये रथ स्थाप्य मेच्युत यावदेतान् निरीक्षेह योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यमस्मिन्नरणसमुद्यमे। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषाच महीक्षितान् उवाच पार्थ पश्यैतान् संवेतान् कुरुनीति तत्रापश्यत् स्थितान् पार्थः पिन्थ पितामहान् आचार्यान् मातुलान् भ्रातन् पुत्रान् पौत्रान् स्खिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेयः सर्वान् बन्धून् वस्थितान्। अर्जुन उवाच दृष्ट्वेम स्वजन कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखच परिशुष्यति वेप्थुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंस्ते हस्तात्वक्चैव परिध्यते न शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजन्माहवे न कांक्षे विजयम कृष्ण न च राज्यम सुखानिच किन्नो राज्येन गोविंद किन भोगैर्जीवितेन वा येषामर्थे कांक्षित नो राज्यम भोगाः सुखानिच इमेव स्थिताः युद्धे प्राणास्त्यक्त्वा धनानिच आचार्याः पितरः पुत्रास्तथैवच पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु महीकुरुते निहत्य धार्तराष्ट्रान्नाः का प्रीतिः स्याज्जनार्दन
पापमेवाश्रयेदस्मान्हत्वैतानात्तायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रांस बान्धवान् स्वजन हि कथ हत्वा सुखिनः स्याम माधव यद्यपेतेन पश्यन्ति लोभोपचेतसः कुलक्षयकृतं दोषमित्रद्रोहेच पातकम् कथा न नेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलकृतस्नम धर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णे जायते वर्णसंकरः संकरो नरकायैव कुलघ्नाना कुलस्य च पतन्ति पितरो हेषा लुप्तपिण्डोदकक्रियाः दोषिरेतिह कुलघ्नाना वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणा मनुष्याणा जनार्दन नरके नियत वासो भवतीत्यनुशुश्रूम अहो बत महत्पाप कर्तुं व्यवसिता वयम् यद्राज्य सुखलोभेन हन्तुं स्वजन्मुद्यताः यदि माम प्रतीकारं शस्त्रं शस्त्रपाण्यः धार्तराष्ट्रा रणे हन्युस्तन्मे क्षेमतर भवेत् एवमुक्त्वार्जुनः सख्ये रथोपस्थ उपाविशत् विसृज्य सश्र चाप शोकसंविघ्नमानसः